ॐ श्रौं ऋणविमोचननृसिंहस्तोत्रम् ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहमहं भजे। स्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापज्ञं कद्रूजविषनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसन्नितम् अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। इति ऋणविमोचन नृसिंहस्तोत्रम् सम्पूर्णम्। ॐ